गुरुभ्यो नमः। हरिः ओं श्री गणेशाय नमः। श्रीमात्रे नमः। ओं कामेश्वर्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 2 अध्यायं 7 पाण्डव चरितम्। ओं नमः चण्डिकायै सूत उवाच पञ्चानां द्रौपदी भार्या सामान्या सा पतिव्रता पञ्चपुत्रास्तु तस्याः स्युर्भर्तृभ्यो अतीव सुन्दराः अर्जुनस्य तथा भार्या कृष्णस्य भगिनी शुभा सुभद्राया हृता पूर्वं जिष्णुना हरिसम्मते तस्यां जातो महावीरो निहतोऽसौ रणाजिरे अभिमन्युर्हता तत्र द्रौपद्याश्च सुता किल अभिमन्योर्वरा भार्या वैराटी च अतिसुन्दरी कुलान्ते सुषवे पुत्रं मृतो बाणाग्निना शिशुः। जीवितः स तु कृष्णेन भागिनेय सुतः स्वयं द्रौणि बाणाग्निर्दग्धः प्रतापेनाद्भुतेन च परीक्षिणेषु वंशेषु जातो यस्माद्वरः सुतः तस्मात् परीक्षितो नाम विख्यातपृथिवीतले निहतेषु च पुत्रेषु धृतराष्ट्रो अतिदुःखितः तस्थौ पाण्डवराज्ये च भीमवाग्बाणपीडितः गान्धारी च तथा तिष्ठतु पुत्रशोकाद्दुराभृशं सेवां दयोर्दिवारात्रं चकारोऽर्थो युधिष्ठिरः विदुरोऽप्यति धर्मात्मा प्रज्ञानेत्रमबोधयन्त् युधिष्ठिरस्यानुमते भ्रातृः यथा शृणोति वृद्धोऽसौ तथा भीमो अतिरोषितः वाग्बाणेनाहनत्तं तु श्रावयन् संस्थिताञ्जनान् मया पुत्रा हता सर्वे दुष्टस्यान्धस्य तेरणे दुःशासनस्य रुधिरं पीतं हृद्यं तथा भृशं पुनक्तिपिण्डमन्दोऽयं मया दत्तं कथत्रपः द्वां च वक्त्वा स्ववच्चापि वृथा जीवत्यसौ जनः एवं विधानिरीक्षाणि श्रावयत्यनुवासरम् आश्वासयति धर्मात्मा मूर्खोऽयमिति च ब्रुवन् 18 वर्षाणि स्थित्वा तत्रैव दुःखितः धृतराष्ट्रो वनेयानं प्रार्थयामास धर्मजम् अयाचत धर्मपुत्रं धृतराष्ट्रो वृकोदरेण सर्वेषां कृतमद्रौदैहिकं न कृतं मम पुत्राणां पूर्ववैरमनुस्मरन् ददासि ते तनं मह्यं कृत्वा च वौर्वदैहिकं गमिष्येऽहं वनं दप्तुं तपस्वर्गफलप्रदम् एकान्ते विदुरेण उक्तो राजा धर्मश्रुतशुचिः धनं दातुं मनश्चक्रे धृतराष्ट्राय चार्दिने समाहूय निजान् सर्वान् उवाच पृथिवीपतिः धनं दास्ये महाभागा पित्रे निर्वापकामिने तच्छ्रुत्वा वचनं भ्रातुः ज्येष्ठस्यामित तेजसः संग्रहो येस्य महाबाहुः मारुति कुपितो ब्रवीत् धनं देयं महाभाग तव दुर्मन्त्रितेनाथ दुःखं प्राप्ता वने वयं द्रौपदी च महाभागा समानीता दुरात्मना विराटभवने वासः प्रसादा तव सुव्रत दासत्वं च कृतं सर्वैः मत्स्यस्यामितविक्रमैः देविता त्वं न ज्येष्ठः प्रभवे संक्षयः कथं शुभकारो विराटस्य हत्वा भुवं तु मागतं बृहन्नला कथं जिष्णुः भवेत् बालस्य नर्तकः कृत्वा वेषं महाबाहो योषाया वासवात्मजः काण्डीव शोभितौ हस्तौ कृतौ कङ्कणशोभितौ मानुषं च वपु प्राप्य किं दुःखं स्यात् ततः परं दृष्ट्वा वेणीं कृतां मूर्ध्नि कज्जलं लोचने अपृष्ट्वा च महीपालं निक्षिप्तोऽग्नेर्मया गृहे दग्धुकामश्च पापात्मा निर्दग्धोऽसौ पुरोचनः कीचका निहता सर्वे त्वामपृष्ट्वा जनाधिप न तथा
निहता सर्वे सभार्या धृतराष्ट्रजाः मूर्खत्वं तव राजेन्द्र गन्धर्वेभ्यश्च मोचिताः दुर्योधनादयः कामं शत्रवो निगडीकृताः दुर्योधनाहितायाद्य धनं दातुं त्वमिच्छसि नाहं ददे महीपाल सर्वथा प्रेरितस्त्वया इत्युक्त्वा निर्गतं भीमे त्रिभिः परिवृतो नृपः ददौ वित्तं सुबहुलं धृतराष्ट्राय कृत्वा ऊर्ध्वदैहिकं सर्वं गान्धारी सहितो नृप प्रविवेशवनं तूर्णं कुन्त्या च विदुरेण च सञ्जयेन परिज्ञातो निर्गतोऽसि महामतिः पुत्रैर्निवार्यमाणापि शूरसेनसुता गता विलपन् भीमसेनोऽपि ददन्ये चापि कौरवाः गङ्गातीरात् परावृत्य ययुः सर्वे गजाह्वयम् ते गत्वा जाह्नवीतीरे शतयूपाश्रमं शुभं कृत्वा तृणैकुटिं तत्र तपस्ते समाहिताः गतानि अब्धानि षट् तेषां यदा याता हि तापसाः युधिष्ठिरस्तु विरहाद् अनुज्ञातिदं विदुरं च महात्मानं सञ्जयं च महामतिं रोचते यदि सर्वान् व्रजाम इति मे मतिः ततस्ते भ्रातरः सर्वेषु भद्रा द्रौपदी तथा वैराटी च महाभागा तथा नागरिका जनः प्राप्ता सर्वजनैः सार्धं पाण्डवा दर्शनोत्सुका आह शतयूपाश्रमं प्राप्य ददृशु सर्व एव ते विदुरो न यदा दृष्टो धर्मस्थं पृष्टवांस्तदा क्वास्ते स विदुरो धीमांस्तमुवाचाम्बिकासुतः विनिरक्तश्चरते चत्ता निरीहो निष्परिग्रह कुतोऽप्येकान्तसंवासी ध्यायत्येऽन्तः दृष्ट्वोवाच महीपालो वन्देऽहं त्वां युधिष्ठिरः तस्थौ श्रुत्वा च विदुरः स्थाणुभूत इवानगः क्षणेन विदुरस्यास्यान्निःसृतं तेज अद्भुतं लीनं युधिष्ठिरस्यास्ये धर्मांशत्वात् परस्परं क्षत्ता जहौ तदा प्राणाजुषोचाति युधिष्ठिरः दाहार्तं तस्य देहस्य कृतवानुद्यमं नृपः शृण्वतस्तु तदा राज्ञो वागुवाचा शरीरिणि विरक्तोऽयं च न दाहार्हो यथेष्टं गच्छ भूपते श्रुत्वा ते भ्रातरः सर्वे षष्ठोर्गङ्गाजले मले गत्वा निवेदयामासु मुनयोन्ये महात्मानः चागता धर्मनन्दनं कुन्दिप्राह तदा व्यासं संस्थितं शुभदर्शनं कृष्णकर्णस्तु पुत्रो मे जातमात्रस्तु वीक्षितः मनो मे तप्यतेत्यर्थं दर्शस्यस्वत्तपोदनः समर्थोऽसि महाभाग कुरु मे वाञ्छितं प्रभो गान्धारी उवाच दुर्योधनो रणे गच्छद्वीक्षितो न मया मुने तं दर्शय मुनिश्रेष्ठ पुत्रं मे त्वं सहानुजं सुभद्रोवाच अभिमन्युं महावीरं प्राणादप्यधिकं प्रियं द्रष्टुकामास्मि सर्वज्ञ दर्शयाद्य तपोधन सूत उवाच एवं विधानि वाक्यानि श्रुत्वा सत्यवती स्वतः प्राणा सर्वांस्ताच्च समाहूय युधिष्ठिरपुरोगमान् तुट्टाव विश्वजननीं स्नात्वा पुण्यसरिज्जले प्रकृतिं पुरुषारामां सगुणां निर्गुणां तथा देवदेवीं ब्रह्मरूपां मणिद्वीपातिवासिनीं यदा न वेदा न च विष्णुरीश्वरो न वासवो नैव जलातिपस्तथा न वित्तपो नैव यमश्च पावकः तदासि देवी त्वमहं नमामि तां जलं न वायो न दरा च न चाम्बरं गुणा न तेषां न चेन्द्रियाण्यहं मनो न बुद्धिर्न च दिक्मकुः शशि ददासि देवीं त्वमहं नमामि ताम्
इमं जीवलोकं समादाय चित्ते गुणैर्लिङ्गकोशं च नीत्वा समाधौ स्थिता कल्पकालं नयस्यात्ममन्त्रा न कोऽप्यस्ति वेत्ता विवेकं गतोऽपि प्रार्थयत् एष मां लोको मृतानां दर्शनं पुनः नाहं क्षमोऽस्मि मातस्त्वं दर्शयाशु जनान् मृतान् सूत उवाच एवं स्तुता तदा देवी माया श्रीभुवनेश्वरी स्वर्गादाहूय सर्वान् वै दर्शयामास पार्थिवान् दृष्ट्वा कुन्ती च कान्तारी सुभद्रा च विरडजा पाण्डवा मुमुदुः सर्वे वीक्ष्य प्रत्यागतान् स्वकान् पुनर्विसर्जितास्तेन व्यासेनामिततेजस स्मृत्वा तदा पृष्ट्वा ययुः सर्वे पाण्डवा मुनयस्तथा राजा नागपुरं प्राप्तः कुर्वन् व्यासकथां पति इति श्रीमद्देवी भागवतमहापुराणे अष्टादशसहस्र्यां संहितायां द्वितीयस्कन्धे पाण्डवानां कथानकमृतानां दर्शनं वर्णनं नाम सप्तमोऽध्यायः। ओं श्रीजगदम्बार्पणमस्तु।